लेख सततं स्मरधेयम् लिखनूतन विषयेषु हि बहु संस्कृतलेखा लिखनूतन विषयेषु हि बहु संस्कृतलेखान् बहु संस्कृतलेखान् बहु संस्कृतलेखान् सर्वेभ्यः नमस्कारः इदानीं मुख्यातिथिवर्यस्य अनुमतिं स्वीकृत्य अहं कार्यक्रमं आरब्धुम् इच्छामि मम नाम विष्णुप्रसाद उपाध्यायः अस्ति अहं संस्कृत संवर्धन प्रतिष्ठाने वरिष्ठ शोधाध्येता रूपेण कार्यं करोमि नमस्कारः बर्केडी महोदयः आगतः खलु नमस्कारो उपस्थितोऽस्मि नमस्कारः वयम् आरम्भं करिष्यामः एवमेव ओम् जी सर्वेभ्यः नमस्कारः अधुना मुख्यातिथिवर्यस्य अनुमतिं स्वीकृत्य अहं कार्यक्रमम् आरब्धुम् इच्छामि सिंहादुत्थाय कोपात् धड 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 धावमाना भवानी दैत्यानां दिव्यशस्त्रैः तड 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 त्रोटयन्ती शिरांशी तेषां रक्तं पिबन्ती घुटु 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 प्रेक्ष्यमाणा पिशाची खिक्का खिक्का हसन्ती खत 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 खड्गहस्ता पुनातु सर्वेभ्यः नमस्कारः अस्मिन् पुस्तकविमोचनकार्यक्रमे उपस्थितान् सरस्वती समुपासकान् विदुषः अहं स्वागतीकरोमि आचार्यपरम्परा विद्यते यत् शुभकार्यात् प्राक् मङ्गलस्य आचरणं क्रियते अतः अधुना अहं मङ्गलाचरणं करोमि हरिः ॐ इखे त्वा इखे तोर्जे त्वा वायवसत देवो वः सविता प्रार्पयतु सरेष्ठतमा या कर्मण आप्यायद्वमग्न्या इन्द्राय भागम् प्रजावतीरनमीव आयक्ष मामावसते न ईशतमाघसग्गुं
सो ध्रुव असमिन् गोपातौ स्यात् बह्वीर्यजमा नसिय पशुन् पाहिः हरिः ओम। अद्य अस्मिन् पुस्तक विमोचन कार्यक्रमे मुख्यातिथि रूपेण विराजन्ते केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिचराः आचार्याः श्रीनिवास बरखेडी महोदयाः। एतेषां स्वागतार्थं तथा च संस्कृत संवर्धन प्रतिष्ठानस्य परिचयार्थं अहं कार्य संपादने नैपुण्यं प्राप्तवन्तं संस्कृत संवर्धन प्रतिष्ठानस्य कार्यपालाधिकारिणं श्रीमन्तं लक्ष्मी नरसिंहन महोदयं निवेदयामि। सर्वेषां कृते नमस्कारः। अद्य अस्माकं सौभाग्यमस्ति श्रीमान् श्रीनिवास प्रोफेसर श्रीनिवास वर्केडी महोदयः अस्य कार्यक्रमस्य अध्यक्षतां अध्यक्षरूपेण अपि च पुस्तकत्रयस्य कोर्स् त्रयस्य अपि विमोचनार्थं अङ्गीकृत्य पुनः तत्र अस्मिन् तस्य समयं किञ्चित् निष्कासितवान् इति प्रथमं यावत् धन्यवादं वदामि महोदयाय। श्रीनिवासवर्केडी महोदयः संस्कृतक्षेत्रे सुपरिचितः एव, यथा सूर्यस्य यत् इन्ट्रोडक्षन् एव अपेक्षा न भवति तथैव महोदयः चिन्मया विश्वविद्यालये कर्णाटकसंस्कृतविश्वविद्यालये राम्टेक् कविकुलगुरु कालिदास संस्कृतविश्वविद्यालये कुलपतिरूपेण कार्यं कृतवान् अस्ति। इदानीं सेंट्रल संस्कृत यूनिवर्सिटी केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिरूपेण इदानीं संस्कृतसेवां करोति। महोदयस्य संस्कृतक्षेत्रे विद्यमान सर्वविध प्रकारक तन्त्रांशे अपि च विषयेषु अपि शास्त्रेषु अपि सः उत्तम कार्यं कृतवान् अस्ति। एतादृश संस्कृतसेवकः सेंट्रल संस्कृत यूनिवर्सिटी सदृश भारतसर्वकारस्य संस्कृतप्रचाराय संस्कृतस्य कार्यनिर्वहणार्थं यत् या संस्था अस्ति तत्र इदानीम् अग्रेसररूपेण तस्य रथं तस्य रथस्य सारथिरूपेण अस्ति इति अतीव अस्मिन् काले यस्मिन् काले संस्कृतस्य प्रचारे अथवा तस्य भिन्नभिन्नप्रकारकरूपेण यत् करणीयमस्ति तेषां सर्वेषां विषये अपि महोदयस्य अनुभवः अस्ति। सः एतत् सर्वं स्वयमेव कृत्वा भिन्नभिन्नसन्दर्भे दर्शितवान् इति कारणेन एतादृश एक महत् कार्यम् उचिते काले उचिते स्थाने महोदयः आगतवान् इति अहं चिन्तयामि। ईश्वरस्य तस्य प्लान् मध्ये एतद् एक महत् कार्यमिति। संस्कृतसंवर्धनप्रतिष्ठानं संस्कृतप्रचार प्रसार कार्ये सर्वविधसंस्थानाम् अपि इदानीं करोति इति कारणेन वयं महोदयस्य समयं प्राप्तवन्तः इति अहं सन्तोषम् अनुभवामि। महोदयाय स्वागतम्। अपि च अस्मिन् कार्यक्रमे संस्कृतसंवर्धनप्रतिष्ठानस्य डाक्टर् चान्दकिरण सलुजा महोदयः अपि च भिन्नभिन्न
संस्कृत सेंट्रल संस्कृत यूनिवर्सिटी इत्यस्य केन्द्रेषु ये इदानीं फेसबुक लाइव मध्ये वा उत जूम मीटिंग मध्ये वा ये आगतवन्तः तेषां सर्वेषां अपि स्वागतं उक्त्वा अहं संस्कृत संवर्धन प्रतिष्ठानस्य इदानीन्तन कार्य विषये किञ्चित् निमिषद्वयं अहं वक्तुं प्रयत्नं करोमि। संस्कृत संवर्धन प्रतिष्ठानेन संस्कृत ट्यूटोरियल इति एनसीईआरटी पुस्तकानां षष्ठ कक्षातः द्वादश कक्षा पर्यन्तं विद्यमान सीबीएसई एनसीईआरटी पुस्तकानां अध्यापकानां कृते यत् अपेक्षितं भवति तेन क्रमेण ट्यूटोरियल्स निर्मितं वर्तते। तत् छात्राणां कृते अपि लाभाय भवति, तेषां अभिभावकानां पितरौ अपि तेन लाभान्विताः भविष्यन्ति। प्रथमकक्षातः पञ्चमकक्षापर्यन्तं विद्यमानपुस्तकानां संस्कृतभारती बेङ्गलूरुतः प्रकाशितपुस्तकानि वयं स्वीकृत्य अक्षराभ्यासः अपि च प्राथमिकस्तरे यदस्ति तस्यापि वयं कृतवन्तः। अपि च एन् सि ई आर् टि पुस्तकानि प्रथमकक्षातः दशमकक्षापर्यन्तं विद्यमान गणित विज्ञान समाजविज्ञानपुस्तकानि अर्थशास्त्रम् इत्यादि इत्यादि यानि पुस्तकानि सन्ति तेषां सर्वेषामपि प्रथमकक्षातः दशमकक्षापर्यन्तं विद्यमान संस्कृतपुस्तकानां किमर्थमिति ज्ञाने एन् सि ई आर् टि संस्कृतमाध्यमपुस्तकानि न कृतवती आसीत् सा संस्था, अतः वयं तेषामपि संस्कृतमाध्यमेन अनूद्य एन् सि ई आर् टि पुस्तकं यथा भवति तथैव वयं स्थापितवन्तः। अष्टमकक्षापर्यन्तं ट्यूटोरियल्स् अपि सन्ति, अतः कश्चन इदानीं संस्कृतमाध्यम विद्यालयम् आरम्भं कर्तुम् इच्छति, संस्कृतमाध्यमेन पठितुम् इच्छामि इति वदन्ति चेत् इदानीं तु पुस्तकानि उपलब्धानि सन्ति। अग्रे नवमदशमकक्षायाः इदानीं पुस्तकानां परिवर्तनं भवति इति एन् ई पी 2020 आगतम् इति कारणेन तत्र किञ्चित् वयं न कृतवन्तः। अष्टमकक्षापर्यन्तम् इदानीम् उपलब्धमस्ति। तद्वत्तेव योग आयुर्वेद भगवद्गीता वेदान्त काव्य ज्योतिष गणित नाट्यशास्त्र संगीतशास्त्र न्यायशास्त्र शिल्पशास्त्र वास्तुशास्त्र अर्थशास्त्र धर्मशास्त्र रसायनशास्त्र इत्यादि संस्कृत ज्ञान परंपरायां विद्यमान भागेषु यथा इंग्लिश फॉर अकाउंटेंट, इंग्लिश फॉर लॉयर्स, इंग्लिश फॉर इंजीनियर्स, इंग्लिश फॉर डॉक्टर्स इति भिन्न भिन्न रीत्या तत्र पाठ्यते, तथैव गणिते विद्यमान शब्दानां परिचयं गणितस्य यः पाठ्यक्रमः अस्ति तत्र दत्तमस्ति, येन यः कोऽपि भारतीय गणित शास्त्रे विद्यमान पुस्तकानि अध्ययनं कर्तुम् इच्छन्ति चेत् अनेन पाठ्यक्रमेण ते समर्थाः भवन्ति इति एतद् रूपेण डाक्टर् चान्दकिरण सलुजा महोदयस्य मार्गदर्शने एतानि पुस्तकानि अपि च अहं वदामि कोर्सस् इत्येव शब्दं वयम् उपयोगं कुर्मः, तेषां पाठ्यक्रमाणां वयं निर्माणं कृतवन्तः। सेल्फ स्टडि रूपेण अस्ति एतत् सम्पूर्णमपि लर्न् संस्कृत डाट् आन्लैन् अपि च लर्न् संस्कृत डाट् वर्ल्ड् इति जालपुटे ई लर्निङ्ग् कोर्सस् रूपेण उपलब्धम् अस्ति। सन्तोषस्य विषयः एषः, प्रथम कोर्स् चतुष्टयं योग आयुर्वेदसाहित्यं वेदान्तदर्शनं श्रीमद्भगवद्गीता इति कोर्स चतुष्टयम् इदानीं सेंट्रल संस्कृत यूनिवर्सिटी द्वारा आन्लाइन माध्यमेन सर्टिफिकेट कोर्स अपि च डिप्लोमा कोर्स रूपेण तत्र स्वीकृतमस्ति, तत्र वयम् इदानीं आरम्भं कृतवन्तः। उप त्रयशीति जनाः तत्र युक्ताः, तेषां साप्ताहिक कक्षाः समारम्भाः तेषां आरम्भः अपि जातः, इदानीं छात्राः उत्तमरीत्या पठन्तः सन्ति। एतत् प्रप्रथमं फस्ट् बैच इदानीं जायमानमस्ति। सर्टिफिकेट कोर्स षाण्मासिकं भवति, डिप्लोमा कोर्स एकवर्षात्मक कालः तत्र भवति। एवमेव वयं सरस्वती भवन लाइब्रेरी मध्ये इन्फोसिस फाउंडेशन द्वारा कंसर्वेशन एंड प्रिजर्वेशन ऑफ मैन्युस्क्रिप्ट्स इति विषये वयं इदानीं तत्र एक प्रोजेक्ट स्वीकृतवन्तः, तत्रापि कार्यम् उत्तमरीत्या प्रचलति। यदा प्रोफेसर राजाराम शुक्ल महोदयः आसीत् तस्मिन् काले आगतमासीत्, परन्तु कोरोना कारणेन एप्रिल मासात् गतवर्षस्य एप्रिल मासात् तत्र कार्यं प्रचलति, सारी आगस्ट् मासात् जुलै अन्ते आरम्भः जातः, यदा
तत्र कोरोना रिलैक्सेशन अभवत् तदा वयम् आरम्भं कृतवन्तः अनन्त अपि च इदानीं वयं तन्निमित्तं IGNCA सह मिलित्वा एव एतत् कार्यं कुर्वन्तः स्मः ई भारती सम्पत् इति तत्र वर्केडी महोदयस्य मुख्य योगदानमस्ति यदा वैस चान्सलर्स मीट आसीत् तस्मिन् काले सर्वे मिलित्वा ई भारती सम्पद् इति तत्र एक सर्चबल कंटेंट संस्कृत क्षेत्रे संस्कृत पुस्तकानां तत्र उपलब्धि भवेत् इति मत्वा तत्र परिष्कृत पुस्तकानि तत्र भवेत् इति विचिन्त्य ई भारती सम्पद् इति तस्य आरम्भः जातः नेशनल संस्कृत यूनिवर्सिटी मध्ये तस्य 2017 मध्ये तस्य आरम्भः आसीत् तदनन्तरं तस्य कार्यरूपम् इदानीम् आगतं तत्र उप 500 पुस्तकानि इदानीं पर्यन्तं परिष्कृत्य स्थापितानि सन्ति निरन्तरं प्रचलति संस्कृतसंवर्धनप्रतिष्ठानं संस्कृतभारती च अपि च अन्य विश्वविद्यालये ये इदानीं दिल्ली विश्वविद्यालये अनन्तरं भिन्नभिन्न जयपुर अपि च भास्करवर्मा दर्भङ्गा इत्यादि सर्वत्रापि वयम् एतत् वर्कशाप् कार्यशालां संस्थाप्य तत्र छात्रान् योजितवन्तः अध्यापकाः अपि तत्र युक्ताः सन्ति एवं क्रमेण तत्र तस्य कार्यवर्धनं जायमानमस्ति एवं क्रमेण adhyapanam.in इति एक जालपुटं संस्कृत अध्यापकानां कृते अन्ततो गत्वा संस्कृतसंवर्धनप्रतिष्ठानस्य मूलभूतं मुख्यं कार्यं भवति संस्कृतप्रचारार्थं संस्कृतशिक्षकाः तत्र empowered, enabled अध्यापकाः एव संस्कृतस्य उत्तम संस्कृतप्रचारकार्यं तेषां द्वारा एव भवति इति अवगम्य वयं संस्कृतशिक्षकाणां प्रशिक्षणकार्ये इदानीं पूर्णरूपेण कृतवन्तः तत्र सलुजामहोदयस्य मार्गदर्शने शिक्षकसन्दर्शिका इति एक उत्तम अत्युत्तम हेण्ड्बुक् फार् संस्कृत टीचर्स् तद् बहिः आगतं प्रथमभागः पूर्वमेव प्रकाशितः द्वितीयभागस्य प्रकाशनम् इदानीम् अग्रे भवति तत्र एव तस्मिन्नेव क्रमे अद्यतन कश्चन एकम् अभ्याससारिणी इति अपि अस्ति एतादृशं तत्र अद्य अस्माकम् अध्यापकप्रशिक्षणम् ई लर्निङ्ग् कोर्सस् विद्यालयेषु संस्कृतप्रचारार्थम् इति एतानि कार्याणि इदानीम् संस्कृतसंवर्धनप्रतिष्ठानेन क्रियमाणानि सन्ति एतावत् उक्त्वा सर्वेषां कृते नमस्कारम् अहं निवेद्य इदानीम् अग्रे कार्यस्य कार्यं नयतु इति विष्णु महोदयं निवेदयामि धन्यवादः महोदयः भवताम् अल्पेन कालेन संस्थायाः परिचयः प्रदत्तः अधुना एतेषां पाठ्यपुस्तकानां निर्माणं किमर्थम् अभूत् एतेषु पाठ्यपुस्तकेषु के अंशाः सन्ति एतेषां पाठ्यपुस्तकानाम् उद्देश्यं किमस्ति इत्यादिषु विषयेषु बोधनार्थम् अहं राष्ट्रपतिः इति सम्मानेन सम्मानितम् अहर्निशं शास्त्राभ्यासे रतं ऋषितुल्यं जीवनं यापयमानं संस्कृतसंवर्धनप्रतिष्ठानस्य मार्गनिर्देशकं श्रीमन्तं चान्दकिरणसलूजामहोदयं निवेदयामि धन्यवादः सर्वेभ्यः नमस्कारः सम्मान्यः श्रीनिवास वरखेडीजी अस्माकं कृते तु अत्यन्तं हर्षस्य सौभाग्यस्य विषयः यत् अद्य पुस्तकानां विमोचनं भवतां ध्वनिः न्यूनः आगच्छति इदानीं अधुना जी इदानीम् आगच्छति अस्माकं सौभाग्यस्य विषयः यत् अस्मिन् कार्यक्रमे भवान् अस्ति यतः अहं जानामि यत् भवान् अपि सर्वदा एतेषु कार्येषु संलग्नः निमग्नः भवति इति अनेकवारम् अस्माकं चर्चा भवति एव यथा लक्ष्मीजी उक्तवान् अस्माकं कार्यं यत् मुख्यरूपेण अस्ति
तत् शिक्षक प्रशिक्षणम् अस्ति परन्तु तस्य कृते सामग्र्या निर्माणस्य आवश्यकता अस्ति। वयं जानीमः अधुना प्रायः वर्ष द्वि पूर्वम् अस्माकं नूतन राष्ट्रीय शिक्षा नीतेः घोषणा आसीत्। तत्र अनेके बिन्दवः सन्ति, तेषु बिन्दुषु एकः विशिष्टः विषयः अस्ति यत् शिक्षायाः स्वरूपं भारतस्य प्राचीन ज्ञानं विज्ञानम् इति अधिकृत्य भवेत् इति। तत्र बहु स्पष्ट रूपेण लिखितं तत्र वर्तते कि यह राष्ट्रीय शिक्षा नीति 2020-21वीं शताब्दी की पहली शिक्षा नीति है जिसका लक्ष्य हमारे देश के विकास के लिए अनिवार्य आवश्यकताओं को पूर्ण करना है। यह नीति भारत की परंपरा और सांस्कृतिक मूल्यों के आधार को बनाए रखते हुए 21वीं सदी की शिक्षा के लिए आकांक्षित लक्ष्यों जिनमें SDG 4 सम्मिलित है के संयोजन में आदि बिंदवा तत्र सन्ति। तत्रैव विशेष रूपेण एकः बिंदुः उल्लिखितः अस्ति, तत्र उल्लेखम् अस्ति, उल्लेखः तत्र वर्तते, यह नीति मूल रूप से इस सिद्धांत पर आधारित है कि शिक्षा से न केवल साक्षरता और संख्या ज्ञान जैसी आधारभूत क्षमताओं के साथ साथ उच्चतर स्तर की तार्किक और समस्या समाधान संबंधी संज्ञानात्मक क्षमताओं का विकास होना चाहिए अपितु नैतिक सामाजिक और भावनात्मक स्तर पर भी व्यक्ति का विकास होना आवश्यक है। ऐसा कोई विशिष्ट बिंदु अस्ति। वस्तुतः शिक्षा को समाजाय एव भवति। इस बिंदु को ध्यान में रखते हुए संस्कृत समाधान प्रतिष्ठान ने अपनी सामग्री के निर्माण का एक प्रण लिया था, 2015 में लिया था, शिक्षा नीति 2020 में आती है, वयं कार्यस्य आरम्भं पूर्वमेव कृतवन्तः। यथा महोदय लक्ष्मी महोदया उक्तवान् एव, तस्मिन् सन्दर्भे अद्य वयं पुस्तकत्रयस्य विमोचनं कुर्मः। एकं पुस्तकम् अस्ति प्रशासनस्य भाषा। वयं जानीमः प्रशासनम् अनिवार्यम् अस्ति, परन्तु प्रशासनं समाजाय भवति। अतएव अस्य पुस्तकस्य यत् वैशिष्ट्यम् अस्ति, समाजाय केन प्रकारेण वयं प्रशासनस्य स्वरूपं दास्यामः। मैंने संकेत दिया कि समाज के साथ इसका गहरा संबंध है, इसलिए हमने पहले ही इसके पूर्ववाक में प्रीफेस में स्पष्ट रूप से लिखा है, प्रजा सुखे सुखम राज्यः, प्रजा नाम च हिते हितम, नात्म प्रियम हितम राज्यः, प्रजा नाम तो हितम हितम। यह प्रशासन का एक मुख्य लक्ष्य है। भारत में प्रशासन की प्रक्रिया धर्म प्रधान है और धर्म मूल्य है, धृति क्षमा दमोस्तेयम शौचम इंद्रिय निग्रह धीर विद्या सत्यम अक्रोधो दशकम धर्म लक्षणम। यहां से इस पुस्तक का प्रारंभ होता है कि अत्र यत्किंचित वयं वदिष्यामः प्रशासन संदर्भे एतानि मूल्यानि अधिकृत्य एव वदिष्यामः। पुस्तक में जो भी विषय लिए गए हैं, मुख्य रूप से हमारा लक्ष्य है जैसा प्रशासन से भाषा, भाषा का स्वरूप कैसा हो और उसके माध्यम से हम कैसे प्रशासन को प्राचीन भारतीय प्रशासन के पाठ पढ़ सकते हैं। उसके अंतर्गत जितने भी हमने पाठ लिए हैं, ये भी पाठ तत्व स्वीकृत सन्ति, प्राय सर्वेषां पाठानां लक्ष्यं समाजम अधिकृत्य अस्ति। उदाहरण स्वीकुर्मः अजन्त शब्दानां परिचयः, तस्मिन् संदर्भे धर्मस्य दश लक्षणानि इति उद्देश्यमेव स्थापितवन्तः एवं च सामग्र्यः निर्माणं कृतवन्तः। कथाः सन्ति, संवादाः सन्ति, नाटकरूपेण तत्र सामग्री वर्तते और विशेष बात अभ्यासों की है, क्योंकि संस्कृत प्रमोशन फाउंडेशन मानकर चलता है कि अभ्यास ही मुख्य रूप से किसी भी विषय का प्रतिपादन करता है। अनंत शब्दों के लिए हमने कहा, दंडस्य ही भयात् सर्वं जगत् भोगाय कल्पते। अनेन प्रकारेण अस्माकं लक्ष्यम् आसीत् यत् जनः यत् प्रशासनं पठेयु तत्र ते इदमपि जानीहु समाजाय कः लाभः। चाणक्य नीति हो,
अथवा मनुस्मृति हो अथवा इसी प्रकार के धर्म शास्त्रीय जो ग्रंथ हैं तेभ्य ग्रंथेभ्य सामग्री संग्रही वयम अत्र स्थापित बनता है। और सभी संपूर्ण सामग्री के संदर्भ हैं और विशेष रूप से व्याकरण के सभी तत्वों को सिखाने के पीछे एक लक्ष्य था कि यदि व्याकरण अधिकृत जना सिद्धा भवन्ति ते स्वयं अग्रे पठितुम सिद्धा भविष्यन्ति अतः स्वाध्याय संदर्भे एषा सामग्री तत्र वर्तते। अस्माकं द्वितीय पुस्तकम यत् अद्य विमोचनार्थम अस्ति भारतीय गणित परंपरा। वयं जानीमः भारतस्य वैशिष्ट्यं गणिते अस्ति, अनेके ग्रंथा तत्र सन्ति, परंतु हमारा विद्यार्थी उस परंपरा से परिचित नहीं है। इति अधिकृत्य वयं चिन्तितवन्तः किमर्थं न वयं गणित संदर्भे कार्यं कुर्मः। एषा प्रथमा भागः अस्ति, अग्रे अपि प्रचलति। अत्रपि वयं विशेष रूपेण अभ्यासान स्थापितवन्तः। अनेक जो ग्रंथ हमारे संबद्ध रहे हैं गणित शास्त्र से, वहां की सामग्री ली है। माननीय एमडी श्रीनिवास जी के अध्यक्षता में समिति ने कार्य किया है, चेन्नई में मुख्य रूप से यह कार्य किया है। कार्तिक जी हैं, मोहन जी हैं, वेंकट, इस प्रकार से विभिन्न जो इस विषय में निमग्न लोग रहे हैं एषां द्वारा इदं कार्यं कृतम् अस्ति। वयम् अनेकानि तत्र उदाहरणानि दत्तवन्तः। ज्ञानवर्धिनी के संदर्भ में जो विभिन्न प्रकार के श्लोक की हैं, श्लोकों में पदच्छेद अन्वय भावात् अस्माकं शैली अस्ति, तस्मिन् संदर्भे वयं कार्यं कृतवन्तः। अतः संस्कृत परंपरायां गणितस्य याने याने कार्याणि सन्ति तान् ग्रंथान् स्वीकृत्य एव वयम् अस्य पुस्तकस्य निर्माणं कृतवन्तः। इस पुस्तक का अंग्रेजी संस्करण भी है, क्योंकि बहुत से लोग चाहते थे जो संस्कृत नहीं जानते लेकिन भारतीय ज्ञान परंपरा के अंतर्गत गणित पढ़ना चाहते थे। फॉर देम वी इंट्रोड्यूस दिस बुक इन इंग्लिश आल्सो एंड वी आर थिंकिंग दैट द नेक्स्ट बुक विल आल्सो बी थ्रू दैट वन एंड स्लोली एंड ग्रेजुअली वी विल गेट दिस बुक इन ऑल द लैंग्वेजेस ऑफ इंडिया। तमिल में कार्य प्रारंभ हो चुका है, तमिल भाषायाम अस्य कार्यस्य आरंभ अभवत् एवमेव कन्नड भाषायाम अपि तत्र तेलुगु भाषा भिन्न भिन्न भाषासु संपूर्ण इदं पुस्तकं भविष्यति यतः भारतस्य गणित परंपरा सर्वत्र भवेत् इति अस्माकं अभिमतं वर्तते। अन्यत् एक पुस्तकम् अस्ति अभ्यास सारिणी, यथा लक्ष्मी उक्तवान् एषा अस्माकं कापि विशिष्टा योजना अस्ति। वयं जानीमः संस्कृत भारतः एकं विशिष्टं कार्यम् अस्ति संभाषणस्य पाठनम्। न जाने कति जना सन्ति यान संस्कृत भारती संभाषणं पाठितवती, और माननीय कुलपति जी तो उसके उपाध्यक्ष हैं ही, अखिल भारतीय उपाध्यक्ष हैं, और वे जानते हैं किस प्रकार से संस्कृत भारती कार्य करती है। परंतु अध्यापका नाम कृते अनिवार्य भवति व्याकरण से ऊपर अधिकार भवे। व्याकरण से अनेकानि तत्वानि सन्ति, तत् अनेके अध्यापका सन्ति, ये सूत्राणि अपि यच्छन्ति। तया दृष्ट्या अस्मिन् पुस्तके वयं विशेष रूपेण व्याकरणस्य बिन्दून् स्थापितवन्तः। व्याकरणस्य बिन्दुषु यत्र यत्र आवश्यकता आसीत् वयं प्रचुर मात्रया अभ्यासां दत्तवन्तः। अस्माकं तत् लक्ष्यमस्ति, वयं पुस्तकस्य आरम्भे विधिवन्तः अपि अभ्यासशालिनी सा विद्या करत करत अभ्यास के जड़बती हो सुजान नसरी आवत जात के सिर पर परत निशान। अनेनसह अस्माकं लक्ष्यम अस्ति कि ये भी पठित पाठा संति तेषां बिंदुनाम दृढ़ीकरणं भवे, स्पष्टीकरणं भवे, व्यावहारिकं स्वरूपं भवे, सिद्धांतानां संस्कृत पठन लेखन स्वभाव निर्माणं भवे, भाषणे लेखने च धैर्यस्य आत्मविश्वासे च संपूर्ति भवे, दीर्घकालिक प्रभाविता भवेत् इति। तस्मिन् संदर्भे अत्र अभ्यास शब्दस्य प्रयोगः कृतः वर्तते। अत्रपि अनेके प्रचुराभ्यासाः सन्ति, विशिष्ट बिंदवः बॉक्स मध्ये सन्ति, वर्ग मध्ये सन्ति, सर्वेषां अभ्यासानां अन्ते उत्तराणि अपि सन्ति सर्वेषु पुस्तकेषु, यतः
छात्रा स्वयं पठिष्यन्ति यद्यपि वयं मध्ये मध्ये कक्षां स्वीकुर्मः सर्वेषां पुस्तकानां पाठ्यक्रमाः अपि चलन्ति। अनेन प्रकारेण एतानि त्रीणि पुस्तकानि भारतीय गणित परंपरा की मुख्य हमारी जो योजिका रमा कल्याणी जी है, अभी उनका नाम यहाँ आया, उनके लिए विशेष रूप से हम धन्यवाद देते हैं कि उन्होंने इस पुस्तक का प्रारंभ जिस रूप में हमारे साथ किया, बहुत अधिक परिश्रम के माध्यम से भी इस पुस्तक को लेकर माननीय एमडी श्रीनिवास जी के साथ मोहन जी के सभी पूरा समूह से कार्य करता रहा। इन पुस्तकों के अंत में एक और विशेषता है, इनके मुख पृष्ठों को विशेष रूप से लक्ष्य के साथ जोड़ा है। ये लक्ष्य वास्तव तथा लक्ष्य अधिकृत्य एवं मुख पृष्ठानि स्वीकृतानि सन्ति। हमारे यहाँ संस्कृत संवर्धन प्रतिष्ठान के सभी कार्यकर्ताओं ने बहुत ही परिश्रम के साथ इन पुस्तकों का निर्माण किया है, तो मैं बिना पूछे ही श्रीनिवास वरखेड़ी जी के माध्यम से ही मैं उन सबको बधाई भी दे देता हूँ। इस प्रकार से ये तीन पुस्तकें आज हम लोकार्पित कर रहे हैं और लोकार्पण के लिए माननीय कुलपति जी श्रीनिवास वरखेड़ी जी यहाँ उपस्थित हैं। मैं पुनः कृतज्ञता ज्ञापित करते हुए अहम विरमामि। धन्यवाद। नमस्कार। धन्यवाद महोदय। सर्वेषां बोधनं यथा स्यात् तथा भवद्भिः पाठ्यपुस्तकानां परिचयः प्रदत्तः, एतदर्थम् अहं धन्यवादं ज्ञापयामि। अग्रे पुस्तकविमोचनार्थम् अहं मुख्यातिथिवर्यान् निवेदयामि। भवन्तः दक्षिणपार्श्वे विद्यमानां रज्जुं नुदन्तु इति। अधुना अहं मुख्यातिथिवर्यान् निवेदयामि, भवन्तः स्वकीयेन उद्बोधनेन अस्मान् अलङ्कुर्वन्तु इति। भवति यदनुभावात् एडमूकोऽपि वाग्मि जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः, सकलवचनचेतो देवता भारती सा मम वचस निधत्तां सन्निधिं मानसि च। संस्कृत संवर्धन प्रतिष्ठानस्य निदेशक महोदय, अस्मत् गुरुकल्प आचार्य चांदुक्रीडा सलूजा महोदय, अत्र समुपस्थित सुहृद्वर्य लक्ष्मी नरसिंह महोदय, सर्वस्याप्यस्य प्रकल्पस्य मूलभूत पद्मश्री चिमूकृष्णशास्त्री महोदय, अत्र समुपस्थिताः संस्कृत संवर्धन प्रतिष्ठानस्य मत्सुहृद्वर्याः, आरादपि संयुक्ताः सर्वे संस्कृत बांधवाः। संस्कृत संवर्धन प्रतिष्ठानस्य एतानि कर्माणि युगानुकूलानि इत्युक्ते अस्माभिः सर्वत्रापि युगधर्मः समाचरणीयः। धर्मस्तु महान्, परन्तु युगानुकूलः धर्मः यदि न क्रियेत तर्हि अस्माकं परम्परायाः रक्षणं न भवेत्। धर्मो रक्षति रक्षितः इत्यत्र सनातनोपि धर्मः युगानुकूलः कश्चित् भवति। अधुना अस्मिन् युगे अस्मिन् काले कीदृशो धर्मः आचरणीयः स एव धर्मः तत्र करणीयः। संस्कृतसेवायां रतानाम् अस्माकं कोऽयं युगानुकूलो धर्मः? अद्यत्वे सर्वमपि अन्तर्जालमाध्यमेन प्रवर्तते, किं विद्यापरम्परापि पठनपाठनपरम्परापि
तद् बहिर्नभूता। तस्मात् कोरोना कालात् पूर्वमपि दशवर्षेभ्यः प्रागेव संस्कृत संवर्धन प्रतिष्ठानेन युगधर्माचरणम् आरब्धम्, आन्लैन् माध्यमेन पाठनम् आरब्धम्, तदनुकूला सामग्री निर्मिता, ततश्च आभारतं किम् आविश्वं संस्कृतानुरागिणां संस्कृतभाषिणां संस्कृतरक्तानां संस्कृतजिज्ञासूनां महान् उपकारः जातः। तस्यां शृङ्खलायाम् अद्य त्रयः ग्रन्थाः लोकाय समर्पिताः। तदर्थं संस्कृतसंवर्धनप्रतिष्ठानस्य निदेशकान् आचार्यान् अन्यांश्च विदुषः अहं साधुवादैः विभूषयामि। संस्कृतसंवर्धनप्रतिष्ठानस्य कार्यं नाम विश्वविद्यालयकार्यं वा, कश्चित् विश्वविद्यालयः यादृशं कार्यं कुर्यात् तादृशं कार्यम् अनया संस्थया क्रियते इत्यतः भूयो भूयः अहं पश्यामि। अद्य त्रयो ग्रन्थाः मध्यस्थात् लोकाय समर्पिताः। तदर्थं माम् अत्र अतिथिरूपेण समाहतवत्यः तत्र भवद्भ्यः सर्वेभ्यः अहं धन्यवादान् ज्ञापयामि। किञ्च एतेषु ग्रन्थेषु को विशेषः मया अवलोकितः, मया लक्षितः इत्यहं किञ्चित् उपस्थाप्य मद्वचांसि अत्र उपसंहरामि। तत्र सम्भाषणं संस्कृतसम्भाषणं संस्कृतभाषायाः द्वारं, भाषा नाम सा भवति यत् भाष्यते, या न भाष्यते सा भाषा न भवति। अतएव पाली प्राकृतापेक्षया संस्कृतस्य यत् वैशिष्ट्यं साधितं तत् संस्कृतसम्भाषणे। एवमेव ग्रीक लैटिन इत्यनयोर्भाषयोरपि प्राचीनतमयोरपि भाषयोरपि यत् वैशिष्ट्यं साधितं तत् अस्यां भाषायां लेखनेन नूतनसामग्र्याः रचनेन। यया भाषया नूतनसामग्र्याः रचनं न भवति, यया भाषया न भाष्यते, सा भाषा सर्वथैव लोकात् दूरं गच्छति। अतः अत्र सामग्रीरचनं नाम, काले काले सामग्रीरचनं नाम अत्यन्तं महत्त्वपूर्णः अंशः। संस्कृतसम्भाषणस्य प्रथमसोपानस्य तत्रापि चत्वारि सोपानानि सन्ति, श्रवणं भाषणं पठनं लेखनं चेति चत्वारि सोपानानि अभ्याससारिण्याः अत्र प्रदर्शितानि सन्ति। प्रथमं श्रोतव्यं, श्रोतव्यः, भाषितव्यं, पठितव्यं, लिखितव्यं च। एवञ्च अयं सोपानक्रमः तत्र भाषणेन आरभ्यते। श्रवणं प्रथमं सोपानं, तदनु भाषणम्। एवञ्च तदा धाराप्रवाहरूपेण भाषणं यदा क्रियते, यथा नद्याः प्रवाहे तत्र अनपेक्षिताः अंशाः अपि पतन्ति, नद्याः प्रवाहे तावत् अनपेक्षिताः अंशाः दोषास्तु पतन्त्येव, तत्र मृत् गच्छति, तृणाः गच्छन्ति, अनपेक्षिताः बहवः अंशाः नद्याः प्रवाहे पतन्त्येव, परन्तु शनैश्शनैः प्रवाहः यदा प्रवर्तते प्रवहति शनैश्शनैः दोषाः दूरं गच्छन्ति। नदी स्वच्छजलेन प्रवर्तते, च स्वच्छं जलं यथा स्यात् तथा नद्याः प्रवाहः एव कारणं। परन्तु प्रवाहकाले तत् कुत्र प्रवहेत् इति भवन्तः यदि गङ्गानदीं पश्यन्ति, तत्र सा गङ्गानदी केवलं मृद्भागे न प्रवर्तते, अपि तु शिलाखण्डेषु प्रवर्तते, यत्र
हरि ओम, श्रूयते? श्रूयते महोदय, श्रूयते। यथा शिला भूयिष्ठे क्षेत्रे यदा नदी प्रवहति तदानीं शुद्धा भवति, तथैव व्याकरणशास्त्रं तदुपरि यदा भाषाधारा प्रवर्तते तदानीं शुद्धिं सम्पादयति। अतैव तत्र धारा, भाषायाः धारा, तदनन्तरं शुद्धिः, तदनन्तरं सौष्ठव इति अपेक्षितं भवति। यदि वयं गङ्गायाः प्रवाहं पश्यामश्चेत् आदौ अत्यन्तं कालुष्यपूर्णा प्रवा धारा दृश्यते, शनैः शनैः शिलाखण्डेषु पतिता धारा शुद्धिं सम्पादयति, ततश्च सौष्ठवमपि सम्पादयति, सौन्दर्यं वर्धते। एवञ्च अयं क्रमः कथं सम्पादनीयः इति अभ्याससारिण्याम् अस्माभिः, एवञ्च वस्तुतः व्याकरणशास्त्रं पठितुं बहवो न शक्नुवन्ति, परन्तु व्याकरणशास्त्रस्य भाषाशुद्ध्यर्थम् अपेक्षिताः ये अंशाः, ते अंशाः अभ्याससारिण्याम् आनीताः। तेन समग्रस्य व्याकरणशास्त्रस्य अनभ्यासेपि अभ्याससारिणी ग्रन्थस्य अनुसरणमात्रेण प्रायशः भाषाशुद्धिः अस्माभिः सम्पादयितुं शक्यते। तत्र नैकानि उदाहरणानि मया दृष्टानि। अत्र कथम् एकत्र क्वचित् कथं लक्षितम् इत्युक्ते, एवम् उच्चैः पठ्यताम् इति उच्चैः पाठार्थं कश्चन गद्यभागो दत्तः। तत्र लङ् प्रयोगः कथं करणीयः, वस्तुतः केचित् आक्षिपन्ति संस्कृतभारत्या यद् भाषणं क्रियते तस्मिन् भाषणे केवलं तत्तवत् प्रत्ययान्ताः शब्दाः प्रयुज्यन्ते इति केचन आक्षिपन्ति, परन्तु तैः एतत् ज्ञातव्यं, तत् शनैः सोपानमात्रं दर्शितम्। आदौ तत्तवत् शब्दैः सरलभाषया सम्भाषणं क्रियतां, तदनु शनैः शनैः अभ्यस्य शुद्धभाषया सम्भाष्यताम् इति कृत्वा लङ् प्रयोगकालः कश्चन निर्दिष्टः, तस्मिन् काले एव लङ् प्रयोगः कर्तुं शक्यते। अत एव तत्र उच्चैः पठ्यताम् इत्यत्र पठ्यभागे मया केचन किञ्चित् गद्यभागः, कश्चन गद्यभागः दृष्टः, यत्र लङ् प्रयोगः कथं करणीयः इति शनैः शनैः तत्र निर्दिष्टमस्ति। तेन भाषाभ्यासकस्य जनस्य क्लेशं विना सुखमेव अनायासं सः लङ् प्रयोगान् कर्तुं प्रभवति। अन्यथा जनाः कदाचित् मया दृष्टमस्ति एवं प्रयोगान् कुर्वन्ति, यद्यपि लङ् प्रयोगे अ इति योजनीयं भवति अभवत् अ इति योजनीयं, कदाचित् कथम् अभ्यासः दुरभ्यासः भवति इत्युक्ते अ इति योजनीयम् इति निमात्रं मनसि कृत्वा प्रचलति, अप्रचलत् इति प्रयोगं कुर्वन्ति, तथा न भवति, प्राचलत् इति प्रयोगः भवेत्, परन्तु अ इति कुत्र योजनीयम् इति ते न जानन्ति। सर्वत्र क्रियापदस्य आदौ अ इति योजनीयम्, अन्ते इकारः त्याज्यः इति तावत् नियमं जानन्ति, परन्तु तेन अन्यथा प्रयोगः सम्भवति। अतः अभ्यासपुस्तकमाश्रित्य, अभ्याससारिणी पुस्तकमाश्रित्य ये सम्भाषणम् अनुवर्तयन्ति तेषां धारा भाषाशुद्धिश्च शनैः शनैः सौष्ठवञ्च, एतत् तृतीयं साधितं भवति इत्यतः अहं भाषाभ्यासकान् सर्वानपि जनान् अहम् अनुरुन्धे, भवन्तः अभ्याससारिणीम् आश्रित्य, यतः जनाः अधुना स्वस्वलोके निवसन्तः, अन्यान्यस्थलेषु निवसन्तः सम्भाषणम् अभ्यस्यन्ति, तदानीं दोषाः सम्भाविताः भवन्ति। तद् द्वावपि, त्रयः अपि, चत्वारः अपि गृहे विद्यमानाः अभ्याससारिणीम् अनुसृत्य यदि भाषन्ते तर्हि दोषाः न्यूनाः भवन्ति, तदर्थम् अभ्यासपुस्तकम् अवश्यम् आश्रयणीयम्। मया बहुकालात् पूर्वम् एसेन्शियल् इङ्ग्लिश् इति पुस्तकम् आश्रित्य पठितम्, आङ्ग्लभाषा पठितम्, तत्र आङ्ग्लसारः तत्र कृतः, व्याकरणं विना व्याकरणसारांशः तत्र आनीतः अभ्यासकाले, एवञ्च भाषाभ्यासकाले सहजैः भाषोदाहरणैः व्याकरणनियमाः कथं योजनीयाः इति तत्र बहु सुन्दरं चतुर्भागात्मकं किञ्चित् पुस्तकं मया अधीतम् आङ्ग्लभाषायाः अध्ययनकाले, एवञ्च तादृश एव प्रयासः अधुना अभ्याससारिणी मध्ये दृश्यते। द्वितीयः अंशः, अद्य मम अत्यन्तं रुचिकरः
जहतः अहं प्रशासने समागतोऽस्मि, अहं प्रशासकोऽस्मि, अतः मदर्थं काचित् किञ्चित् पुस्तकं संवर्धनप्रतिष्ठानेन अद्य समानीतमिति अहं कार्तिज्ञं प्रकटयामि। संस्कृतं पठ्यतां प्रशासकैः संस्कृतं पठ्यते, प्रशासनरताः जनाः अपि संस्कृतं कथं पठेयुः, तत्र यतः विषयः संस्कृतभाषा चेत् पृथक् कर्तुं नैव शक्यते। यदि विषयं पृथक् कृत्य केवलं विषयं पाठयामः, भाषां त्यजामः इत्युक्ते तदानीं विषयः कदाचिदपि न सिद्ध्यति। यदि प्रशासने भारतीयता समानेतव्या तर्हि भारतीं इत्यतः भारतीयानां भारतीयतार्थं पुस्तकं प्रशासन स्मरामि। सम्भाजी शिवाजीपुत्रः प्रशासनशब्दावलीं निर्मितवान् इति श्रूयते। बुधभूषणग्रन्थे सः बुधभूषणमिति संस्कृतग्रन्थं, शिवाजीमहाराजः केवलं शास्त्रेण राज्यं न अस्थापयत्, सः शास्त्रेणापि स्वपुत्रं सम्यक् अध्याप्य संस्कृतपण्डितं कृत्वा तद्वारा मराठी उर्दू अरब्बीभूयिष्ठां प्रशासनशब्दावलीं निष्कास्य सः तत्र संस्कृतभूयिष्ठमराठीशब्दावलीम् आनीतवान् इति इतिहासे दृश्यते। तदर्थम् अद्य संस्कृतभारत्या संस्कृतद्वारा प्रशासनस्य नूतनः उपक्रमः यः कृतः, तत्र राजधर्मभाषारूपेण संस्कृतस्य प्रयोगः कथं कर्तुं शक्यते इति उदाहरणरूपेण इदं पुस्तकं प्रवर्तते, तदर्थं नूनम् अभिनन्दामि। तृतीयं तावत् शास्त्रपरम्परा, भारतीयशास्त्रपरम्परा, तत्र अस्माभिः बहुभ्यः कालेभ्यः प्रायशः चतुश्शतवर्षेभ्यः व्याकरणं प्रवर्तितं। व्याकरणद्वारा मस्तिष्के गणितव्यवहारः समानीतः, एवञ्च भारते तावत् गणितस्थानं व्याकरणं स्वीकरोति, परन्तु कालेन अधुना काले गणितं विना शास्त्राणि न प्रवर्तन्ते। तस्मात् गणितस्य सम्यक् अध्ययनम् अपेक्षितमेव आधुनिकविज्ञानयुगे, परन्तु भारतीयगणितस्य यद् योगदानं शून्यमस्ति इति उच्यते। भारतीयगणितस्य योगदानं शून्यं एव भारतीयगणितस्य योगदानम्, एतावदेव वयं जानीमः। तदनु सामग्री तावत् शून्यमस्ति, तत् पठनीयं चेत् भारतीयगणितम् अधिकृत्य किं पठनीयं चेत् सामग्री शून्यमस्ति। अतः प्रथमवारम् एतादृशः कश्चन सरलमानकसंस्कृतेन भारतीयगणितपरम्पराम् आश्रित्य शास्त्रग्रन्थः कश्चन अत्र विरच्य दत्तः इति मादृशानां महान् उपकारः सञ्जातः इत्यहं मन्ये। अहम् अद्यैव अवलोकितवान् अष्टौ परिकर्माणि कथं सरलभाषया गणितस्य अष्टौ परिकर्माणि कानि भवन्ति इति, सङ्कलितव्यवकलिते प्रत्युत्पन्नोऽथ भागहारश्च वर्गस्थस्य मूलञ्च घनघनमूले तथैवेतानि इति पाटीगणितग्रन्थस्य श्लोकम् उद्धृत्य तस्य सरलभाषया अनुवादं कृत्वा सङ्कलनं योगः, व्यवकलनं योगः, गुणनं प्रत्युत्पन्नं संहतिः, भाजनं भागहारः इति क्रमेण ताः परिभाषाः सरलभाषया सोदाहरणैः पाठितास्सन्ति। तत्रापि विशिष्य कथामुखेन गणितम्, एतत् भारतस्य वैशिष्ट्यं, पद्यमुखेन गणितं भारतस्य वैशिष्ट्यम्, एतत् सर्वम् अत्र सरलसंस्कृतेन अस्माभिः, एतत् सर्वम् इतः परं प्रायशः गणितं पाठयितुम् उत्तमा सामग्री। अस्माकं संस्कृतमहाविद्यालयेषु, संस्कृतविश्वविद्यालयेषु गणितपाठनार्थम् उत्तमा काचित् सामग्री तत्र भवद्भिः रचिता, विशिष्टैः विद्वद्भिः अत्र मम आश्चर्यं जातं। दशमस्तमसीति कथां गृहीत्वा सङ्कलनव्यवकलनस्य पाठनं कृतं, तत्रापि यथा गणितस्य मूलं सप्तं यदस्ति, संयोगभेदा गुणनागतानि शुद्धिश्च भागो गतमूलमुक्तं व्याप्तं समीक्ष्य उपचय क्षयाभ्यां विद्यादिदं द्वयात्मकमेव शास्त्रम्। आर्यभटीयभाष्यस्य गणितपादस्य एकं पद्यं द्वयात्मकमेव भाषा, ततो गत्वा सङ्कलनं व्यवकलनं चेति द्वयमेव गणितम् इति यत् मूलं सूत्रं, यद् अधुना मोडर्न् मेथमेटिक्स् इत्यस्य सूत्रम् इत्युच्यते, परन्तु
प्राचीन काले अस्माकं भारत भारतीयैः गणितविद्भिः एतादृशं कुत्र वक्तव्यम् एतत् सर्वम् अस्माभिः केवलं कुत्रचित् म्यूसियं मध्ये केवलं गणितम् एव आसीत् इति श्लोकद्वयं वयं पठामः, परन्तु सामग्री सहितम् एतत् पुस्तकं महते उपकाराय अभवत् इति अहं नितराम् आनन्दितोऽस्मि। एतान् ग्रन्थान् संवर्धनप्रतिष्ठानस्य विद्वद्भिः रचितान् लोके समर्पयितुं वयम् अहं चिन्तयामि एतत् अस्माकमपि उपकाराय अभवत्। अस्माकं संस्कृतविश्वविद्यालयस्य प्राक्शास्त्रीस्तरे गणितस्य बोधनाय प्रायशः एषः ग्रन्थः उत्तमप्रकल्पः भवेदित्यहं चिन्तये। अहं न जानामि, मम अहम् एतादृशं प्रस्तावम् अवश्यं करिष्यामि, येन संस्कृतच्छात्राः अपि उपकृताः भवेयुः। एवम् अस्मिन् कर्मणि लोकार्पणकर्मणि मामपि संयोज्य भवन्तः माम् आनन्दितं कृतवन्तः इत्यतः भवद्भ्यः सर्वेभ्यः विशिष्य चान्दकिरणमहोदयेभ्यः आचार्येभ्यः मद्गुरुकल्पेभ्यः एवम् अन्येभ्यश्च सुहृद्वदेभ्यः मदीयानि कार्तज्ञानि निवेद्य विरमामि विस्तरात्। धन्यवाद महोदय। धन्यवाद आचार्य सर। मान्यवर कुलपति जी, एषा कार्यक्रमः यः आसीत् तत्र पुस्तकस्य विमोचनमपि अस्ति, पुनश्च ई लर्निंग अपि अस्ति। सो वयं यथा पूर्वं विभिन्नान् पाठ्यक्रमान् तत्र स्वीकृतवन्तः, एवमेव अहं चिन्तयामि विभिन्नेभ्यः विश्वविद्यालयेभ्यः वयं पाठ्यक्रममपि दास्यामः। भवान् बहु सम्यक् रूपेण पुस्तकानि दृष्ट्वा अवलोक्य पठित्वा यत् उक्तवान्, अहं चिन्तयामि तत् किञ्चित् अद्भुतम् अस्ति। अधुना यदि एतादृशी पुस्तकानि सर्वेभ्यः विश्वविद्यालये अपि गच्छन्ति, अहं तु चिन्तयामि भवान् तत्र साहाय्यं करिष्यति एव। अस्माकं विश्वविद्यालयस्य विभिन्नेषु परिसरेषु अपि यदि एतानि पुस्तकानि तत्र गच्छन्ति, न्यूनतया सर्वे किञ्चित् द्रक्ष्यन्ति इति। पुनः शिक्षक सन्दर्शिकादि पुस्तकानि अथवा यानि अन्यानि पुस्तकानि सन्ति तत्तु छात्राणां कृते अपि भविष्यन्ति, यथा प्रशासनस्य भाषा आदि भिन्न डिप्लोमा मध्ये वयं स्वीकरिष्यामः। परन्तु गणितस्य सन्दर्भे विशेषरूपेण वदामि, अग्रे अपि तत् पुस्तकानि आगमिष्यन्ति। यदि अस्य पाठ्यक्रमस्य प्रारम्भः IKS मध्ये इंडियन नॉलेज सिस्टम मध्ये यदि अस्माकं विश्वविद्यालयेषु भवति, तो हम चिन्तयामि बहु उपकारः भविष्यति अस्माकं सन्दर्भे, वस्तुतः संस्कृतम् अस्माकम् उपकारं करोति इति। तो तया दृष्ट्या मम एक प्रार्थना अपि अस्ति, वयम् अग्रे एवं करिष्यामः इति अहं चिन्तयामि, विश्वसिमि अपि। धन्यवादः। धन्यवादः आचार्यचराः, भवतां प्रेरणादायीनि वचांसि निश्चयेन अस्माकं कृते ज्ञानवर्धकानि भविष्यन्ति इति अहम् आशासे। वयम् इदानीं कार्यक्रमस्य अन्तिमे घट्टे स्मः। अधुना अहं धन्यवादज्ञापनार्थं संस्कृतसंवर्धनप्रतिष्ठानस्य परियोजनाधिकारिणं श्रीमन्तं शङ्करलालसोनीमहोदयं निवेदयामि। सभी को नमस्कार। SPF is thankful to Professor Srinivas Varakheri, Vice Chancellor, Central Sanskrit University, for sparing his valuable time from his busy schedule. His praiseworthy words of appreciation and showing way forward will certainly induce enthusiasm and vigor in Team SPF to perform even better in time to come. SPF is also thankful to other staff members and students of CSU who have digitally joined us to witness the launch of this course for the success of today's event and beyond. We are thankful to
our trusted secretary, Dr. Chamukrishna Shastri ji, who proactively keeps guiding SPF to promote Sanskrit as a vehicle to spread ancient Indian knowledge. We are fortunate to have Dr. Chand Karan Saluja ji as our academic director and trustee for handholding guidance on daily basis through his vast knowledge bank and experience. We are also thankful to Sri M.D. Srinivas ji, President, Center for Policy Studies, and Dr. Rama Kalyani for guiding the team of writers of Bharatiya Ganit Parampara. We are thankful to Dr. M.V. Mohan, Mr. R.S. Venkat Krishna, and Mr. N. Karthik as writers of Bharatiya Ganit Parampara, Dr. Apoor Sharma, Dr. Manmohan Sharma, and Mr. Prem Prakash Paneru as writers of Abhyas Sarani, and Sri Vishnu Prasad Upadhyay, Mr. Abhishek Mukherjee, and Ms. Lakshmi Priya as writers of Prashasana Shibhasa. Finally, we are thankful to Executive Officer Sri Lakshmi Narasimhan Mahoday ji for the coordination and among different teams during content selection and writing of these courses and in making today's event successful. And last but not least, we are also thankful to ONGC CSR team for sponsoring SPF to launch these courses, to select these courses, and time to time guide us for performing better and better. Thanks all the participants for joining us. धन्यवादः महोदयः अधुना आचार्यचराणाम् अनुमतिं स्वीकृत्य अहं शान्तिमन्त्रद्वारा कार्यक्रमस्य समापनं करोमि ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखवाग् भवेत् ॐ शान्तिः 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 सर्वेभ्यः नमस्कारः नमस्ते धन्यवादः पुनः पुनः वर्केडि महोदयाय प्रणामाः धन्यवादः च